नमस्ते अष्टदशश्लोकी निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि अत्वा सुचनमाहवे श्रीभगवानुवाच योगस्थस्कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते कर्मेन्द्रियाणि संयम्य यहास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा विद्यासारस उच्यते शान्तिलाभाञ्जपरिज्ञानं कल्पनः सत्यकेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिः न चिरेणाधिगच्छति अनेन्द्रियमनोबुद्धये पुण्यमोक्षपरायणः विगते च भयक्रोधो सदा मुक्त एव सः युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः दैवी हेषा गुणमयी मम माया दुरतया मामेवैकशक्तिः अग्निज्योतिर्हर्षितः शल्लासा उत्तरायणं तत्तप्रयादागच्छन्ति ब्रह्मविदोषणाः अपितेत्सु दुराचारो भजने मामनन्यमा साहुदेव सदमन्दभ्यः सम्यग्दः सिदोजितः यो मामसमनाम्रेच वेत्ति लोकमहेश्वरम् असम्मूढसमद्वेषो सर्वपापे प्रमुच्यते मत्परमधर्मपरमो मत्तत्संयवर्तितः निर्वैरः सर्वभूतेषु यः सदा मेति पाण्डव श्रेयो नित्यानमभ्यासः ज्ञानाह्यानान् विशिष्यते ध्यानकर्मफलं त्यक्त्वा ध्यानचान्तिरनन्तरं क्षेत्रज्ञं चाभिमन्विते सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं वतं मम मांसयोर्विचारेण भक्तियोरेण सेवते सगुणसमभिक्तेव्य ब्रह्मभूयाय कल्पते निर्माणमोहाधृतसन्ददोष अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वेति मुक्ता सुरदुःखसप्न गच्छन्ति मूढा परमव्ययन्ता यशास्त्रविधिमुत्सृज्य वर्तते कामकारिणः न सिद्धिमवाप्नोति न सुसन्त्यपरान्ते प्रसादासौम्यत्वं मान्यमात्मनिग्रहः भावशं शुचिरित्येत्य तपोमानसमुच्यते सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः गीतासारविदं पुण्यं यः पठेत् सुसमाहितः विष्णुलोकमवाप्नोति भयशोकविनाशनम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अष्टादशश्लोकी गीता हरि ओम्।